प्रिय प्रेक्षकाः अत्र चतुर्ग्रहयोग चिन्तामेव वयं कुर्मः। अत्र चतुर्ग्रहयोगे आगताः ग्रहाः अन्तर्भूताः ग्रहाः आदित्यः कुजः शुक्रः शनिश्च भवति। येषां चतुर्णां ग्रहाणां संयोगे योगे जातः पुमान् कीदृशः भवति इति कल्याणवर्मा विशदीकरोति स्पष्टीकरोति। आदावेव श्लोकमिमं पठन्तु। विकलो नीचाचारो विषमाक्षो बन्धुविद्युष्टः सूर्यकुजशुक्रसौरैः पराभवं सर्वतो याति। अनन्तरं श्लोकस्य अस्य विशदीकरणमेव अहमत्र करोमि। अस्मिन् योगे जातः पुमान् विकलः भवति, सः अङ्गपरिमितः भवति इत्यर्थः। पुनः सः पुरुषः नीचाचारः भवति, नीचम् आचरति इति नीचाचारः। सः नीचानाम् आचार्ये तत्परः अथवा सः नीचाचारे तत्परश्च अस्ति। नीचः इत्यस्य अनुचितकुलकर्म इत्यर्थः। अत्र कर्मणः औचित्यं नास्ति, अनौचित्यमेव वर्तते, अतः एव नीचाचारः इति वक्तुं शक्यते। पुनः सः विषमाक्षः भवति, विषमे अक्षिणि यस्य सः विषमाक्षः, सः असमाक्षः भवति। अस्य अक्षिणोः समत्वं नास्ति, असमत्वमेव विद्यते, अतः एव असमाक्षः इति कथ्यते। पुनः सः बन्धुभिः विद्युष्टः भवति, बन्धुविद्युष्टः भवति, बन्धुभिः विद्युष्टः भवति। विशेषेण द्वेष्टः विद्युष्टः, बन्धुभिः विद्युष्टः बन्धुविद्युष्टः, सः बन्धुविद्वेषी भवति इत्यर्थः। पुनः सः नरः सर्वतः पराभवं याति, सः सर्वतः पराभवम् अत्र पराजयं याति। सः सर्वत्र अपराजितः न पराजितवान् एव वर्तते इत्यर्थः। अत्र चतुर्णां ग्रहाणां योगः समीचीनयोगः न भवति, अत्र योगस्य असमीचीनत्वम् एव वर्तते। धन्यवादः।